वन्दे गुरूनीश भक्तानि समीशावतारकन् तत्प्रकाशंश्च तच्छक्ति कृष्णचैतन्यसङ्गोकम् वन्दे श्रीकृष्णचैतन्य नित्यानन्दौ सहोदितौ गौरदये पुष्पवन्तौ चित्रौ सन्दौ तमोनुदौ अनर्पितचरिं चिरात् करुणयावतीर्णः कलौ समर्पयितुमुन्नतोज्ज्वलरसं सभक्तिश्रियं हरि पूरटसुन्दरद्यूति कदम्बसन्दीपिता सदा हृदयकन्दरे स्फुरतु वः सचिनन्दन श्रीराधाया प्रणयमहिमा कीदृशोबानयोऽयिवासाद्यो जेनाद्भूतमधुरिमा कीदृशो मदीयः सौखं चास्मदनुभवतः क्रीडिशं वेति लोभात् तद्भावाड्डसमोजने शचीगर्भसिन्धौ हरिन्दु सङ्कर्षणः कारयतो यसायि गर्भादसायि च पयोहब्धिसायि शेषश्च जस्यांशकला सनित्यानन्दाखराम शरणं ममास्तु अद्वैतं हरिणाद्वैताचार्यं भक्तिं संसनात् भक्तावतारो मीशं तमाद्वैताचार्यमावये पञ्चोतत्त्वात्मकं कृष्णं भक्तरूपस्वरूपकं भक्तवता